Krishna Krishna Hari Om Bhagini Hari Om Shubha Sayankalaha Kushalam Va Aam Kushalam Kutra Gacchanti Asti Oh Mamata Agacchanti Asti Vidya Api Agatavati Vayam Aksharam Gacchantyah Smaha Kimartam Balan Preshayitum Va Na Kevalam Balan Vayamapi Samskrutam Patamaha Samskrutam Va Tat Balanam Krute Kalu Na Na Jeshtanam Krute Api Patayanti सर्वाः अत्र मिलितवत्यः कः विशेषः हस्ते किं तत् पुस्तकं वयं संस्कृतं पठितुम् अक्षरं गच्छन्त्यः स्मः ओ अन्या काचित् आगच्छन्ती अस्ति भवत्याः नाम किं मम नाम भवानी अक्षरं गच्छन्ती अस्मि संस्कृतं नाम किं किं पाठयन्ति तत्र सरलतया संस्कृतेन सम्भाषणं लेखनं पठनं गीतञ्च पाठयन्ति स्तोत्राणि ललितसहस्रनाम अपि पाठयन्ति भवत्यः अपि आगच्छन्तु एवं वा अहं तु किञ्चिदपि संस्कृतं न जानामि न आवश्यकम् आरम्भतः पाठयन्ति अस्माकं कृते किमर्थम् अहं तु मम पुत्रीं प्रेषितवती तथा न भगिनि अस्माकं मूलभाषा विद्यते अस्मिन् संस्कृतिः विद्यते प्रतिदिनं टी वी वाट्सप् फेस्बुक् दर्शने एव समयं व्यर्थं कुर्मः वयं प्रतिदिनं श्लोकान् वदामः तस्य अर्थं न जानीमः पुनः वयम् अस्माकं बालानां कृते किञ्चित् वा संस्कृतिः दातव्या खलु तर्हि अहमपि आगन्तुं शक्नोमि वा निश्चयेन मम तु बहु आनन्दः अस्ति इदानीम् अहं कोऽपि संस्कृतेन वदति चेत् अवगन्तुं शक्नोमि मम पुत्री अपि किञ्चित् वदति अस्माकं संस्कृतिः रक्षणीया चेत् संस्कृतम् अनिवार्यम् ममापि समयः अस्ति अहमपि आगच्छामि अस्तु तर्हि वयं सर्वाः मिलित्वा गच्छामः पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् धन्यवादः